अस्माकं भाषा सिंहलभाषा बहूनि वचनानि संस्कृतभाषायाः आगतानि। नमस्कार, भारत एक्सप्रेस देख रहे हैं आप। आपके साथ मैं रूपांशी मिश्रा। आज यानी कि 4 अप्रैल को प्रधानमंत्री नरेंद्र मोदी श्रीलंका की आधिकारिक यात्रा पर रवाना होंगे। पीएम की यह यात्रा 3 दिन की होगी। ये दौरा दोनों देशों के लिए काफी खास है क्योंकि इस दौरान दोनों देशों के बीच कई महत्वपूर्ण मुद्दों पर चर्चा होगी। इन सबके बीच श्रीलंका पहुंची हमारी संवाददाता महिमा कटारिया ने कोलंबो स्थित विवेकानंद योग सेंटर के हेड से खास बातचीत की है। उन्होंने क्या कुछ कहा, सुनिए। हमारे साथ खास बातचीत करने के लिए बुद्धानंद जी मौजूद हैं, जो कि संस्कृत के लेक्चरर हैं। उनसे जानने की कोशिश करते हैं कि संस्कृत की क्या अहमियत है जब श्रीलंका की बात आती है। सो वी वुड like to know the importance Sanskrit as a language holds in Sri Lanka. Okay. अहमपि संस्कृताचार्यः, तस्मात् अहं संस्कृतभाषायां वक्तुम् इच्छामि। अस्माकं भाषा सिंहलभाषा बहूनि वचनानि संस्कृतभाषायाः आगतानि। तस्मात् संस्कृतभाषा कथने, लेखने, भाषणे अति सरला। अपि च भारतदेशतः आगताः विद्वांसः श्रीलङ्काद्वीपे संस्कृतभाषा प्रवर्धने महतीं सेवां कृतः। विशेषवशेन अस्माकं विश्वविद्यालये राहुलसंस्कृत्यायन, बी शास्त्री आदि विद्वांसः अस्मिन् अवसरे संस्मरामि। अपि च श्रीलङ्कायाः नानाविधपर्यटनस्थानेषु अपि च विश्वविद्यालयेषु संस्कृतभाषां अध्ययनं कुर्वन्ति, अपि च पाठयन्ति, पर्यवेक्षणं च कुर्वन्ति। विशेषवशेन श्रीलङ्काद्वीपे संस्कृत भाषां अपि च संस्कृतव्याकरणं, संस्कृतसाहित्यं, वास्तुशास्त्रं, योगशास्त्रं आदि नानाविधविषयशास्त्रेषु नानाविधविषयशास्त्रान् अध्ययनं कुर्वन्ति। तस्मात् संस्कृतभाषां अति संस्कृतभाषा महत्वपूर्णा इति मन्ये। So my second question to you is, how do you take Prime Minister Modi's visit to Sri Lanka when it comes to the cultural ties, the language that we people are speaking, because you're speaking in Sanskrit. So probably what are your expectations from Prime Minister when he will be visiting to Sri Lanka when it comes to culture or the language? प्रारम्भेनैव अस्माकं अग्रमात्य नरेंद्र मोदी सादरेण गौरवेण प्रतिगृह्णामि श्रीलंका द्वीपं। I warmly welcome Prime Minister to Sri Lanka. Actually, अग्रमात्य नरेंद्र मोदी महोदयः श्रीलंका भारतदेशयोः अन्तर्सम्बन्धता प्रवर्धने महतीं महत्कृत्यानि कृतः। एक कारणं स्मरामि अस्मिन् अवसरे। स महोदयः you know श्रीलंका नाम बौद्ध राष्ट्रः। भारतदेशतः बौद्ध दर्शनं श्रीलंकाद्वीपं आगतः। तस्मात् श्रीलंकाद्वीपं बौद्ध राष्ट्रत्वं गतः। तस्मात् अस्माकं श्रीलंकाद्वीपः बौद्धत्वं गतः।
ශ්‍රී ලංකා ද්වීපේ බෞද්ධ ජනා බුද්ධ භූමි වන්දිතුන් නන්තුන් භාරත දේශං ගච්ඡanti. තේ තේෂාං ඒකः අභිප්‍රායः अस्ति. They are our Sri Lankan people have one ambition. They want to worship Lord Buddha's place. That is one of the ambition. My also. So, नरेंद्र मोदी जी अक्रामात्य नरेंद्र मोदी महोदयः कुशी नगर एयरपोर्ट अपि कृतः अस्माकं बौद्धानां प्रयोजनाय. तस्मात् ते अति सुकरेण अतिसुकरेण तद् प्रदेशं गन्तुं शक्नुवन्ति. डिफिकल्टीस् विना दुष्करताः विना. अपि च तत्र एकः कारणः अस्ति. नरेंद्र मोदी महोदयः श्रीलङ्काद्वीपे ICCR सेण्टर् मध्ये नानाविध कृत्यानि कर्तुं उपदेशान् ददाति. सपोर्ट् करोति, उपकारं करोति. तस्मात् ICCR मध्यस्थाने अध्यक्ष अस्माकं अंकुरदत्त महोदयः प्रमुख सर्वे कार्यमण्डल सर्वकार्यमण्डल नानाविध पुण्यकृत्यानि नानाविध सांस्कृतिककृत्यानि कर्तुं कुर्वन्ति. नानाविध कृत्यानि कुर्वन्ति. नानाविध सांस्कृतिककृत्यानि पुण्यकृत्यानि कुर्वन्ति. किं कारणं नरेंद्र मोदी महोदयः तेषाम् अभिवृद्ध्यै अनुशासनाः उपदेशान् ददाति. तस्मात् तस्य आगमनं अस्माकं तस्य आगमनेन वयम् अतीव प्रसन्नाः अतीव प्रीतिं प्राप्ताः भवामः. कथितुं बहु कारणानि सन्ति. देशपालनिकवशेन वा सांस्कृतिकवशेन वा आगमिकवशेन वा अहम् अस्माकं अग्रामात्य नरेंद्र मोदी महोदयं सादरेण गौरवेण अस्माकं राष्ट्रं प्रतिगृह्णामि. तथैव अस्माकं राष्ट्रे सुन्दरत्वं पश्यतु. तथैव there is a Sanskrit saying, अहं स्मरामि संस्कृत उपदेशं वसुधैव कुटुम्बकम्. It is very famous saying in India. I can say that Sanskrit verse, अयं निजक परोवीति वेति गणना लघु चेतसां उदार चरितानांतु वसुधैव कुटुम्बका. अयं निजक परोवीति लघु चेतसां अयं निजक अयं परक इति गणयन्ति. किन्तु
උදාර චරිතානං වසුදා ඒව ඒක කුටුම්බකම්. That is a globalization. අග්‍රාමාත්‍ය නරේන්ද්‍ර මෝදි මහෝදයः නිරන්තරං තත් කාරණං කතයති වදති ස්මරති වයං මනුෂ්‍යාහ වයං ඉච්ඡන්ති සුඛේන ජීවිතුම් තස්මාත් හිංසාං විනා පීඩාං විනා සුඛං ජීවිතුම් වයං ඉච්ඡන්ති තස්මාත් අහං ඒතදවස්ථායං කතිතුමිච්ඡාමි වයං මෛත්‍රේන ජීවාමහ සමාගම්ය वयं लोकं अलंकुरुमः। हमसे बात करने के लिए बहुत बहुत शुक्रिया। तो ये थे बुद्धा जी जिन्होंने साफ तौर से कहा, वसुधैव कुटुंबकम की इन्होंने बात की कि किस तरीके से प्रधानमंत्री नरेंद्र मोदी या भारत हमेशा से ही वसुधैव कुटुंबकम के बारे में बात करता है। वीडियो जर्नलिस्ट रमेश के साथ महिमा कटारिया, भारत एक्सप्रेस।